श्रीरङ्गगद्यम् स्वाधीनत्रिविधचेतना चेतनस्वरूपस्थितिप्रवृत्तिभेदम् क्लेशकर्माद्यशेषदोषासंस्पृष्टम् स्वाभाविकानवधिकातिशयज्ञानबलैश्वर्यवीर्यशक्तितेजःसौशील्य वात्सल्यमार्दवार्जवसौहार्दसाम्यकारुण्यमाधुर्यगाम्भीर्यौदार्यचातुर्य स्थैर्यधैर्यशौर्यपराक्रमसत्यकामसत्यसङ्कल्पकृतित्व कृतज्ञताद्यसङ्ख्येयकल्याणगुणगणौघमहार्णवम् परब्रह्मभूतम् पुरुषोत्तमम् श्रीरङ्गशायिनम् अस्मत्स्वामिनम् प्रबुद्धनित्यनियाम्यनित्यदास्यैकरसात्मस्वभावोऽहम् तदेकानुभवः तदेकप्रियः परिपूर्णम् भगवन्तम् विशदतमानुभवेन निरन्तरमनुभूय तदनुभवजनितानवधिकातिशयप्रीतिकारिताशेषावस्थोचिताशेषशेषतैकरतिरूप नित्यकिङ्करो भवानी स्वात्मनित्यनियाम्यनित्यदास्यैकरसात्मस्वभावानुसन्धानपूर्वक भगवदनवधिकातिशयस्वाम्याद्यखिलगुणगणानुभवजनितानवधिकातिशयप्रीतिकारित अशेषावस्थोचिताशेषशेषतैकरतिरूपनित्यकैङ्कर्यप्राप्त्युपायभूत भक्तितदुपायसंयज्ञानतदुपायसमीचीनक्रिया तदनुगुणसात्विकतास्तिक्यादि समस्तात्मगुणविहीनः दुरुत्तरानन्ततद्विपर्ययज्ञानक्रियानुगुणानादि पापवासनामहार्णवान्तर्निमग्नः तिलतैलवत् दारुवह्निवत् दुर्विवेच त्रिगुणक्षणक्षरणस्वभावाचेतनप्रकृतिव्याप्तिरूप दुरत्यय भगवन्मायातिरोहितस्वप्रकाशः अनाद्यविद्यासञ्चितानन्ताशक्य विस्रंसनकर्मपाशप्रग्रथितः अनागतानन्तकालसमीक्षयाप्यदृष्टसन्तारोपायः निखिलजन्तुजातशरण्य श्रीमन्नारायण तव चरणारविन्दयुगलं शरणमहं प्रपद्ये एवमवस्थितस्याप्यर्थित्वमात्रेण परमकारुणिको भगवान् स्वानुभवप्रीत्योपनीतैकान्तिकात्यन्तिकनित्यकैङ्कर्यैकरतिरूपनित्यदास्यं दास्यतीति विश्वासपूर्वकं भगवन्तं नित्यकिङ्करतां प्रार्थये तवानुभूतिसम्भूतप्रीतिकारितदासताम् देहि मे कृपया नाथ न जाने गतिमन्यथा सर्वावस्थोचिताशेषशेषतैकरतिस्तव भवेयं पुण्डरीकाक्षत्वमेवैवं कुरुष्व माम् एवं भूततत्त्वयाथात्म्यावबोधतदिच्छारहितस्यापि एतदुच्चारणमात्रावलम्बनेन उच्यमानार्थपरमार्थनिष्ठं मे मनस्त्वमेवाद्यैव कारय अपारकरुणाम्बुधे अनालोचितविशेषाशेषलोकशरण्या प्रणतार्तिहरा आश्रितवात्सल्यैकमहोदधे अनवरतविदितनिखिलभूतजातयाथात्म्या सत्यकामा सत्यसङ्कल्पा आपत्सखा काकुत्स्था श्रीमन्नारायणा पुरुषोत्तमा श्रीरङ्गनाथ मम नाथ नमोऽस्तु ते।